इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः दिव्यानंद झा। अथ वार्ताः। केन्द्रीय वित्तमन्त्री निर्मला सीतारामन् उक्तवती यत् नूतना वस्तु सेवा कर व्यवस्था नागरिकाणाम् उपभोगं संवर्धयिष्यति, आर्थिक व्ययं च न प्रभावयिष्यति इति। एकस्याः नैज वार्तावाहिन्याः साक्षात्कारे श्रीमती सीतारामन् अवदत् यत् प्रतिशतं 99 मितेषु वस्तुषु सेवासु च सम्प्रति 0 अथवा 5-18% एव करः प्रदेयः भविष्यति। सा अवोचत् यत् एषः प्रथमः क्षतिपूर्त्यवसरः विद्यते, यतो हि वस्तु सेवा कर विषये समग्र प्रस्तावः केन्द्रेण अभ्युपगतः अस्ति। मन्त्री अवदत् यत् शिलातैलं, मादक पदार्थाः च वस्तु सेवा कर क्षेत्रात् बहिः एव भविष्यन्ति। श्रीमती सीतारामन् अवदत् यत् आत्मनिर्भर भारतस्य उद्देश्यं न केवलं देशे सर्ववस्तूनाम् उत्पादनम् अस्ति, अपितु अनिश्चित वैश्विक व्यापार नीतीनाम् आत्मसम्मानपूर्वकं सम्मुखीकरणम् अपि वर्तते। 100%, because there's more money given already through the income tax cut. The rates are coming down. So the citizen now has a choice to meet his aspirations and his expectations. He cannot say, look, I have the money because the income tax is reduced, but these items are beyond my affordability. Now everything has come down. I'll give you this number which is important. 99% of all the goods and services which are touched by GST are now either in 0 or in 5 or in 18. There's nothing beyond. केन्द्रीय प्रशासनेन सद्यः घोषितेषु अनेकेषु विषयेषु वस्तुसेवा करस्य न्यूनीकरणेन समाजस्य विभिन्नेषु वर्गेषु सुलभता प्रकल्पिता। स्वातन्त्र्यदिने रक्तदुर्गात् प्रधानमन्त्रिणा नरेन्द्रमोदिना सामान्य जनानां कृते वस्तुसेवा कर परिष्काराः घोषिताः आसन्। इदं संशोधनम् अस्य मासस्य 22 दिनाङ्कात् प्रवर्तिष्यते। प्रधानमन्त्रिणः दक्षतर नागरिकानुकूलार्थव्यवस्थायाः निर्माणस्य लक्ष्यं परिपूरयितुम् अस्मिन्नेव मासे 3 दिनाङ्के वस्तुसेवा कर परिषदा करमितिं युक्तियुतं विधातुम् अनुमोदितम्। एतैः परिष्कारैः अनेकेषु क्षेत्रेषु करमितिः न्यूनीकृता, यस्मात् कारणात् नागरिकाणां जीवनं सुलभं जातम्। आकाशवाण्याः वार्ताहरैः सह संवादावसरे दिल्ली निवासी लक्ष्मी नारायणः उक्तवान् यत् इदानीं छात्राः लाभान्विताः भविष्यन्ति। अभी जीएसटी के जो रेट कम किए हैं सरकार ने, हिसाब से मैं ये शिक्षा के क्षेत्र में बहुत अच्छा सराहनीय कदम है। इसमें कम से कम बच्चों की जो पढ़ाई पे इतना खर्चा होता है कि हिसाब से अब देखा जाए तो साथ में जैसे स्टेशनरी है तो उनको वो थोड़ा सस्ता पड़ेगा और उस हिसाब से कदम बहुत ही सराहनीय है। विदेशमन्त्री डॉक्टर सुब्रह्मण्यम जयशंकरः गतवासरे सायंकाले नवदिल्ल्यां भूटानदेशस्य प्रधानमन्त्रिणं शेरिंग तोब्गे इत्येनं मेलितवान्। एकस्मिन् सामाजिकान्तर्जालपटलीये सन्देशे श्री जयशंकरः अवदत् यत् भारत भूटानयोः कालानुसारिणी अद्वितीया च सहभागिता निरन्तरं सुदृढा भवति। केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः अवदत् यत् सः क्षति विषये विस्तृतं प्रतिवेदनं प्रधानमन्त्रिणे अर्पयिष्यति। एकस्मिन् सामाजिकान्तर्जालपटलीये सन्देशे सः अवदत् यत् संकटम् अपारम् अस्ति, परञ्च केन्द्र सर्वकारः पञ्जाबराज्यं संकटात् मोचयितुम् अपेक्षितोपायान् करिष्यति। मॉरिशस देशस्य प्रधानमन्त्री नवीन रामचन्द्र गुलामः अस्य मासस्य 9तः 16 दिनाङ्कपर्यन्तं भारतस्य राजकीय यात्रायां भविष्यति। विदेश मन्त्रालयस्य प्रवक्ता रणधीर जायसवालः अवदत् यत् श्री राम गुलामवर्यस्य भारते एतत् प्रथमं वैदेशिक द्विपाक्षिक भ्रमणं भविष्यति। अस्यां यात्रायां दिल्लीम् अतिरिच्य सः मुम्बईनगरं, वाराणसीम्, अयोध्यां, तिरुपतिं च गमिष्यति इति प्रवक्ता अवदत्। इति वार्ताः।